केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य शृङ्गेरी स्वाध्यायकेन्द्रस्य प्रस्तुतिः स्वाध्यायपाठः। अनादिनिधनं देवं जगत्कारणमीश्वरं प्रपद्ये सत्यसङ्कल्पं नित्यविज्ञानविग्रहम्। निःश्रेयसमिति परमं फलमुद्दिश्य प्रवर्तते वैशेषिकदर्शनं। तस्य निःश्रेयसस्य साधनं तत्त्वज्ञानम्, आत्मतत्त्वज्ञानं। तत्र उपयुज्यते पदार्थतत्त्वज्ञानं। तच्च पदार्थतत्त्वज्ञानं वैशेषिकशास्त्राधीनम् इत्यतः वैशेषिकशास्त्रस्य अध्ययनं निःश्रेयसप्राप्तौ उपयुज्यते। तत्र प्रथमं सूत्रम् अस्ति अथातो धर्मं व्याख्यास्यामः इति। अतः धर्मं व्याख्यास्यामः इति पदच्छेदः। अथ इति आनन्तर्यम् उच्यते, मङ्गलं द्योत्यते। आनन्तर्यं यदि उच्यते तर्हि किं प्रतियोगिकम् आनन्तर्यम् इति वक्तव्यम्। श्रवणादिपटवः असूयारहिताश्च शिष्याः उपसन्नाः यतः अतः शिष्यजिज्ञासा अनन्तरं धर्मव्याख्यानं करिष्यामः। शिष्यजिज्ञासा प्रतियोगिकम् आनन्तर्यम् अत्र अतशब्देन उच्यते। यतोहि अजिज्ञासितं न वक्तव्यम्, असङ्गतं न वक्तव्यम्। तस्मात् अधुना जिज्ञासितम् इत्यतः एषः गुरुः महर्षिकणादः उपदिशति पदार्थतत्त्वं। तत्रापि आदौ धर्मस्य तत्त्वं, धर्मस्य लक्षणम्। अतः इति पञ्चम्यन्तं श्रूयते। तस्मात् लभ्यते श्रवणादिपटवः असूयारहिताः शिष्याः उपसन्नाः यतः। शिष्यस्यापि अपेक्षते योग्यता। एषैव योग्यता श्रवणादिपटुत्वम्, असूयादिरहितत्वं। तथाविधयोग्यतावतां छात्राणां शिष्याणाम् उपसन्नत्वात् समीपमागतत्वात् हेतोः अधुना धर्मस्य व्याख्यानं करिष्यामः वयमिति। पदार्थतत्त्वं खलु निरूपणीयमस्ति, धर्मस्य निरूपणं कुतः इत्यपि प्रश्नः अधुना उदेति। अत्र अग्रिमं सूत्रम् अस्माभिः अवलोकनीयम्। अस्य प्रश्नस्य समाधानं लभ्यते। धर्मविशेषप्रसूतात् द्रव्यगुणकर्मसामान्यविशेषसमवायानां पदार्थानां साधर्म्यवैधर्म्याभ्यां तत्त्वज्ञानान् निःश्रेयसम् इत्यस्ति सूत्रम्। केवलं पदार्थतत्त्वज्ञानं निःश्रेयस उपयोगी मनने नोपयुज्यते। यद्यपि पदार्थतत्त्वज्ञानं मननोपयोगी, मननञ्च निःश्रेयस उपयोगी, तथापि केवलं पदार्थतत्त्वज्ञानं नाम धर्मविशेष असहकृतं पदार्थतत्त्वज्ञानं निःश्रेयस उपयोगी मनने नोपयुज्यते। धर्मविशेषसहकृतं चेत् पदार्थतत्त्वज्ञानं धर्मविशेषवशात्, धर्मविशेषः इत्यनेन निवृत्तिधर्मः विवक्षितः। निवृत्तिधर्मस्य अनुष्ठानेन साकं यदि पदार्थतत्त्वज्ञानं वयं सम्पादयामः तर्हि ततः मनने उपयोगः भवति, निःश्रेयस उपयोगिभूतमनने उपयोगः भवति। इत्यतः धर्मस्यापि निरूपणम् अत्र आवश्यकं, यथा पदार्थतत्त्वस्य निरूपणम् आवश्यकमस्ति। तस्मात् प्रथमसूत्रे एषः महर्षिकणादः प्रतिज्ञातवान् अथातो धर्मं व्याख्यास्यामः।
तत्र आह्निकद्वयात्मके प्रथमे अध्याये समवेत अशेषपदार्थकथनमकारी। एषा दशलक्षणी दशानां लक्षणानाम् अध्यायानां समाहारः। प्रत्यध्यायम् आह्निकद्वयं भवति। अधुना प्रत्येकमपि अध्यायस्य विषयः कः इति प्रतिपादयति ग्रन्थकारः संक्षेपेण एकेन वाक्येन। आह्निकद्वयात्मके प्रथमे अध्याये समवेत अशेषपदार्थकथनमकारी। सम्पूर्णस्य प्रथमाध्यायस्य विषयः इत्थं सङ्गृहीतः अस्ति। समवेत अशेषपदार्थाः प्रथमाध्यायस्य विषयः। समवेताः अशेषाः ये पदार्थाः भवन्ति षट्। सूत्रकारेण अग्रे वक्ष्यमाणः द्रव्यगुणकर्मसामान्यविशेषसमवायाः। यद्यपि अग्रिमग्रन्थेषु तर्कसङ्ग्रहादिषु सप्तपदार्थाः उक्ताः, अभावः इति सप्तमः। अत्र यद्यपि सप्तमस्य अभावस्य उल्लेखः न कृतः, तथापि सः सप्तमः अभावः विवक्षित एव सूत्रकारस्य। अत्र सूत्रे नोक्तः इत्यत्र कारणं प्रतियोगिज्ञानात् अभावज्ञानं सुकरमिति। अभावः किञ्चित् प्रतियोगिक एव भवति, रूपाभावः घटाभावः इत्येवं। स च अभावः किञ्चित् प्रतियोगिकः भवति द्रव्यं गुणः कर्म सामान्यं विशेषः समवायो। तञ्च यदा इमे प्रतियोगिनः ज्ञायन्ते सुस्पष्टं, तदानीं तदभावोऽपि सुज्ञेयः भवति, विज्ञेयः भवति इत्यतः पृथक् तस्य अभावस्य निरूपणं न कर्तव्यम् इत्यतः तस्य अभावस्य उल्लेखोऽपि न कृतः सूत्रकारेण। इत्थञ्च समवेत अशेषपदार्थाः के भवितुमर्हन्ति? द्रव्यं गुणः कर्म सामान्यं विशेषः। षट् पदार्थाः सन्ति भावपदार्थाः। तेषु षष्ठः यः अस्ति समवायः, स च सम्बन्धः। सम्बन्धिनः अवशिष्टाः पञ्च भवन्ति, त एव समवेताः। द्रव्यं समवेतं, गुणः समवेतः, कर्म समवेतं, सामान्यं समवेतं, विशेषोऽपि समवेतः। द्रव्यं भवति आधारः। द्रव्ये तिष्ठति गुणः, द्रव्ये तिष्ठति कर्म, द्रव्ये तिष्ठति सामान्यं, द्रव्ये तिष्ठति विशेषः। यथा उदाहरणं पुष्पम् इति एकं द्रव्यं। द्रव्याणां विभागोऽपि अग्रे प्रदर्श्यते। पृथिवी जलं तेजः वायुः आकाशः कालः दिक् आत्मा मनः इति। पुष्पमिति किं द्रव्यं भवति? पार्थिवं द्रव्यं। तत्र पुष्पे भवति गुणः। कः गुणः? गन्धः अस्ति, रूपमस्ति। क्रियापि वर्तते तस्मिन् पुष्पे। का क्रिया भवति? विकसनं। सामान्यमस्ति, सामान्यं समानधर्मः। कः सामान्यधर्मः? पुष्पत्वं। विशेषोऽपि अस्ति। कः विशेषः? चम्पकत्वं, मल्लिकात्वं। यद्यपि विशेषः द्विविधः अग्रे वक्ष्यते। चम्पकत्वम् इत्यपि एकः विशेषः, विशेषधर्मः। यथा चैत्रे देवदत्ते वर्तते सामान्यधर्मः मनुष्यत्वं, विशेषधर्मोऽपि अस्ति चैत्रत्वं, देवदत्तत्वं। तथैव तस्मिन् पुष्पे वर्तते सामान्यधर्मः पुष्पत्वं, विशेषधर्मः अस्ति चम्पकत्वम्। इत्थं तस्मिन् द्रव्ये कुसुमे गुणः भवति, क्रिया भवति, सामान्यं विशेषः भवति। अतः इमे गुण कर्म सामान्य विशेषाः चत्वारः भवन्ति समवेताः, समवायेन वर्तमानाः, समवायसम्बन्धेन वर्तमानाः। समवायः इति कश्चन सम्बन्धः। सम्बन्धस्य प्रतियोगी भवति, अनुयोगी भवति। यथा भूतले स्थापितः घटः, तस्य भूतलस्य घटस्य च सम्बन्धः भवति संयोगः। तस्य संयोगसम्बन्धस्य प्रतियोगी भवति घटः। तेन सम्बन्धेन तिष्ठति यः, सः प्रतियोगी। कः तिष्ठति? घटः, सः प्रतियोगी। कुत्र तिष्ठति? भूतले। तद्भूतलं भवति अनुयोगी। प्रकृते सम्बन्धः अस्ति समवायः। तेन समवायेन सम्बन्धेन तिष्ठति कः? रूपं, गन्धः। एते सर्वे भवन्ति प्रतियोगिनः समवायसम्बन्धस्य। कुत्र तिष्ठन्ति इमे? पुष्पे। तर्हि पुष्पं भवेत् अनुयोगी। समवेताः
समवायप्रतियोगिनः समवायसम्बन्धेन तिष्ठन्ति के गुणः कर्म सामान्यं विशेषः इति चत्वारः। परमधुना द्रव्यम् अपि समवेतम् इति विवक्षितम्। अधुना उक्तरीत्या द्रव्यमस्ति अनुयोगी समवायी, समवायसम्बन्धस्य अनुयोगी अस्ति, परं तत् द्रव्यं प्रतियोगी अपि भवति। यथा तन्तुषु पटः, तन्तवः पटस्य अवयवाः भवन्ति, अवयवेषु अवयवी तिष्ठति समवायसम्बन्धेन नित्यसम्बन्धेन। अवयवानाम् अवयविना साकं नित्यसम्बन्धः समवायः न तु संयोगः। इत्थञ्च पुनः अत्र समवायसम्बन्धस्य प्रतियोगी कः भवति? पटः, अवयवी। पटः खलु तिष्ठति समवायेन, कुत्र तिष्ठति? तन्तुषु अवयवेषु, अतः तन्तवः अवयवाः भवन्ति समवायसम्बन्धस्य अनुयोगिनः। अनेन क्रमेण तन्तुप्रभृतीनि द्रव्याणि भवन्ति समवायस्य अनुयोगीनि, पटप्रभृतीनि यानि द्रव्याणि तानि भवन्ति समवायस्य प्रतियोगीनि। समवायप्रतियोगित्वं समवेतत्वं समवायसम्बन्धेन वर्तमानत्वम् अस्ति द्रव्यस्य पटस्य। अनेन क्रमेण घटादेः अपि भवति। इत्थञ्च समवेताः पदार्थाः गुणः कर्म सामान्यं विशेषः यथा भवति तथैव द्रव्यमपि भवति। इत्थञ्च समवेताः अशेषपदार्थाः सकलपदार्थाः कति? द्रव्यं गुणः कर्म सामान्यं विशेषः। एतेषां पदार्थानां कथनं निरूपणं वर्तते अस्मिन् प्रथमाध्याये। तत्रापि प्रथमाह्निके जातिमन्निरूपणं, द्वितीयाह्निके जातिविशेषयोः निरूपणम्। प्रत्यध्यायम् आह्निकद्वयं भवति। प्रथमाध्यायस्य प्रथमाह्निके जातिमतां निरूपणं कृतम्। पञ्चपदार्थाः ये उक्ताः समवेतपदार्थाः, तेषु पञ्चसु जातिमन्तः भवन्ति के? त्रयः, द्रव्यं गुणः कर्म। द्रव्ये जातिर्भवति, यथा अधुना दर्शितं पुष्पे भवति जातिः पुष्पत्वं द्रव्यत्वम् इत्येवं। गुणे भवति जातिः, यथा रूपे रूपत्वं गुणत्वं नीलत्वं पीतत्वं। पुनः कर्मणि भवति जातिः, यथा चलनत्वं पतनत्वम् इत्येवं। ततः ऊर्ध्वं सामान्ये जातिर्न भवति, विशेषे जातिर्न भवति। इत्यतः जातिमन्तः अधुना लब्धाः त्रयः एव के? द्रव्यं गुणः कर्म। जातिमतां निरूपणमस्ति प्रथमाध्यायस्य प्रथमाह्निके। द्वितीयाह्निके जातिविशेषयोः निरूपणम्। समवेतपदार्थेषु पञ्चसु गृहीताः त्रयः प्रथमाह्निके, अवशिष्टौ द्वौ जातिविशेषौ, तयोः निरूपणमस्ति द्वितीयाह्निके। आह्निकद्वययुक्ते द्वितीये अध्याये द्रव्यनिरूपणम्। इदानीं द्वितीयाध्यायस्य विषयः सङ्गृह्यते। तत्र पुनः आह्निकद्वयं। प्रथमाह्निके भवति भूतविशेषलक्षणम्, द्वितीय आह्निके भवति दिक्कालप्रतिपादनम्। द्वितीयाध्यायस्य प्रथमाह्निके भूतविशेषलक्षणं भूतविशेषाणां निरूपणम्। भूतद्रव्याणि पञ्च भवन्ति, पृथिवी जलं तेजः वायुः आकाशः। एतेषां पञ्चानां निरूपणमस्ति अस्मिन् द्वितीयाध्यायस्य प्रथम आह्निके। अग्रिमे द्वितीयाह्निके भवति दिक्कालयोः प्रतिपादनम्। नवसु द्रव्येषु पञ्चानां निरूपणं प्रथमाह्निके जातं, ततः परं दिक्कालयोः द्वयोः निरूपणम् अग्रिमाह्निके भवति। आह्निकद्वययुक्ते तृतीये आत्म अन्तःकरणलक्षणम्। तत्रापि आत्मलक्षणं प्रथमे, द्वितीये अन्तःकरणलक्षणम्।
नवसु द्रव्येषु सप्तद्रव्याणां निरूपणं तु जातम्, अवशिष्टं द्वयमेव अस्ति, आत्मा अन्तःकरणमिति। तत्र तृतीयाध्यायस्य प्रथम अन्निके आत्मनः लक्षणम्, अत्र लक्षणं नाम निरूपणं। ततः परम् अग्रिम अन्निके अन्तःकरणस्य निरूपणम्, अन्तःकरणं मनः। चतुर्थाध्यायः अग्रे। आह्निकद्वययुक्ते चतुर्थे अध्याये शरीर तदुपयोगी विवेचनम्। तत्रापि प्रथमे तदुपयोगी विवेचनं, द्वितीये शरीर विवेचनम्। अधुना चतुर्थाध्यायस्य विषयः अवलोकनीयः। चतुर्थाध्यायस्य प्रथमान्निके शरीरोपयोगिपदार्थनिरूपणं कृतं। ततः परं शरीरस्य निरूपणं। शरीर उपयोगिपदार्थाः के भवितुमर्हन्ति इति चिन्तयामः। शरीरं पाञ्चभौतिकमिति कश्चन प्रवादः बहुत्र तत्र पुराणादिषु तथा श्रूयते। न्यायदर्शने वैशेषिकदर्शने च अङ्गीकृतं यत् शरीरं मानुषं शरीरं पार्थिवं न तु पाञ्चभौतिकं। पञ्चभूतानि उपादानभूतानि समवायिकारणानि भवितुं नार्हन्ति अस्य मानुषशरीरस्य, अपि तु पृथिवी एव समवायिकारणम् उपादानमिति। यथा पटस्य अवयवाः तन्तवः, तन्तूनां पुनः अवयवाः, तेषामपि पुनरवयवाः इत्येवं क्रमेण अवयवधारा प्रवर्तते। अस्याः अवयवधारायाः अन्तिमं स्थानं भवति परमाणुः। एवमेव परमाणूनां पुञ्जादेव जायते अवयवी, ततः कश्चिदवयवी, ततः कश्चिदवयवी इत्येवं क्रमेण घटादीनां द्रव्याणाम् उत्पादः। शरीरस्यापि उत्पादः अनेनैव क्रमेण। इत्थञ्च शरीरस्यापि आरम्भकाः सन्ति परमाणवः, तेषां परमाणूनां निरूपणं, परमाणुसद्भावे प्रमाणम्, इदं सर्वं प्रदर्शितमस्ति अस्मिन् प्रथमान्निके। सदकारणवन्नित्यम् इत्यादीनि सूत्राणि भवन्ति। प्रत्यक्ष अप्रत्यक्षाणां संयोगस्य अप्रत्यक्षत्वात् पञ्चात्मकं न विद्यते इति सूत्रम्। इदं प्रसिद्धं सूत्रम्। प्रत्यक्ष अप्रत्यक्षाणां संयोगस्य अप्रत्यक्षत्वात् पञ्चात्मकं न विद्यते। इदं मानुषं शरीरं यत् तस्य उपादानभूतानि द्रव्याणि पञ्चभूतानि भवितुं नार्हन्ति इति प्रतिपादनाय प्रवर्तते इदं सूत्रं। प्रत्यक्ष अप्रत्यक्षाणां संयोगस्य प्रत्यक्षं न भवति। यथा अत्र पुस्तके इदानीं हस्तसंयोगः अस्ति, हस्तपुस्तकसंयोगः दृश्यते। कुतः दृश्यते? संयोगस्य आश्रयीभूतयोः द्वयोरपि द्रव्ययोः, हस्तस्य पुस्तकस्य च प्रत्यक्षत्वात्, दृश्यमानत्वात्। पुनः अत्रैव पुस्तके आकाशसंयोगः अस्ति, कालसंयोगः अस्ति, दिक्संयोगः अस्ति, आत्मसंयोगः अस्ति, परं न दृश्यते। कुतः न दृश्यते? प्रत्यक्ष अप्रत्यक्षाणां संयोगस्य अप्रत्यक्षत्वं। संयोगप्रत्यक्षे यावदाश्रयप्रत्यक्षं कारणमिति नियमः। यस्य संयोगस्य आश्रयीभूतव्यक्तिद्वयमपि प्रत्यक्षमस्ति तस्य संयोगस्य प्रत्यक्षं भवति। यथा हस्तपुस्तकसंयोगस्य। यस्य संयोगस्य आश्रयीभूतव्यक्तिद्वयं न प्रत्यक्षम्, एकं प्रत्यक्षं चेदपि अन्यत् न प्रत्यक्षं, तदानीमपि तस्य संयोगस्य प्रत्यक्षं न भवति। यथा हस्त आकाशसंयोगस्य। संयोगः सर्वोपि द्विनिष्ठः। हस्ताकाशसंयोगः हस्ते आकाशे उभयत्रापि अस्ति। तत्र हस्तस्य प्रत्यक्षत्वेपि आकाशस्य प्रत्यक्षत्वं नास्ति। तस्मात् हस्ताकाशगतसंयोगस्य प्रत्यक्षत्वं नास्ति। इत्थमेव प्रकृते
यदि पञ्चभूतानि उपादानभूतानि सन्ति शरीरस्य तर्हि पञ्चसु भूतेषु अन्तर्गतमस्ति किम् आकाशो वायुरपि अवयवानां संयोगेन खलु जायते अवयवी तर्हि पृथ्वी जल तेजो वायु आकाशानां संयोगेन निष्पन्नम् इदम् अवयवी शरीरम् इति वक्तव्यं स्यात्। आकाशसंयोगः अस्ति चेत् तर्हि आकाशसंयोगः अप्रत्यक्षः इत्यतः एतस्य शरीरस्य कारणीभूतः यः संयोगः तस्य प्रत्यक्षत्वं न स्यात्। ततः शरीरस्यापि अप्रत्यक्षत्वम् आपादयितुं शक्यते। परं प्रत्यक्षमस्ति शरीरं, शरीरस्य उपादानमपि अवयवादिकमपि प्रत्यक्षमेव अस्ति इत्यतः इदं मानुषं शरीरं पञ्चभूत उपादानकं भवितुं नार्हति इति अस्य सूत्रस्य आशयः। पुनः अत्रैव शरीरनिरूपणप्रसङ्गे पृथिव्यादीनां द्रव्याणां कार्यद्रव्याणां पृथिवी जलतेजो वायूनां त्रैविध्यं दर्शितं। तत्पुनः पृथिव्यादिकार्यद्रव्यं त्रिविधं शरीरेन्द्रियविषयसंज्ञकम्। तर्कसङ्ग्रहादिग्रन्थेषु पृथिव्यादीनां चतुर्णां द्रव्याणां त्रेधा विभागः यः दर्शितः तस्य आकरः इदं सूत्रम्। नित्यानित्यभेदेन द्वैविध्यं दर्शितम् अग्रिमग्रन्थेषु पृथिवी द्विविधा नित्या अनित्या इति। अनित्यपृथिव्याः पुनः त्रैविध्यं दर्शितं शरीरेन्द्रियविषयभेदात्। एवमेव अग्रे अनित्यजलस्यापि त्रैविध्यं शरीरेन्द्रियविषयभेदात् तेजसः वायुः अपि तस्य सर्वस्यापि मूलमस्ति इदं काणादसूत्रम्। पुनश्च अत्रैव प्रसङ्गे शरीरस्य द्वैविध्यं दर्शितं योनिजम् अयोनिजम् इति। तत्र शरीरं द्विविधं योनिजमयोनिजञ्च इत्येवम्। इतः परम् अस्माभिः अवलोकनीयमस्ति पञ्चमाध्यायस्य विषयः कः इति। आह्निकद्वयवति पञ्चमे कर्मप्रतिपादनम्। तत्रापि प्रथमे शरीरसम्बन्धिकर्मचिन्तनं द्वितीये मानसकर्मचिन्तनम्। उत्क्षेपण अपक्षेपण आकुञ्चन प्रसारण गमनानीति पञ्चकर्माणि आदावेव दर्शितानि सूत्रकारेण। अस्मिन् कर्मनिरूपणप्रसङ्गे इतोपि बहवः विभागाः प्रदर्श्यन्ते कर्मणां। शारीरं कर्म बहुविधं भवति इति दर्शयति। तत्रापि पुनः प्रयत्नपूर्वकम् अप्रयत्नपूर्वकं कर्म, यत्नपूर्वकम् अयत्नपूर्वकं कर्म इत्येवं बहुविधकर्माणि प्रदर्शयति। यथा सुषुप्तिकाले जायमानं कर्म शरीरस्य इतस्ततः सञ्चलनं भवति, पादस्य सञ्चलनं भवति, तत्सर्वम् अयत्नपूर्वकं कर्म। यत्नपूर्वकाणि कर्माणि बहूनि सन्ति। पुनः अदृष्टविशेषवशात् जायमानानि कर्माणि भवन्ति कानिचन भूकम्पादीनि। एतेषां निरूपणम् अत्र कृतम्। ततः परं षष्ठाध्याये आह्निकद्वयशालिनि षष्ठे श्रौतधर्मनिरूपणम्। तत्रापि प्रथमे दानप्रतिग्रहधर्मविवेकः, द्वितीये चातुराश्रम्य उचितधर्मनिरूपणम्। श्रौतधर्माणां निरूपणं कृतं। श्रुत्युक्तकर्मणां निरूपणं कृतम्। अत्र श्रौतधर्मः इत्यनेन श्रुत्युक्तकर्म विवक्षितं। कर्मणि धर्मशब्दप्रयोगः अस्ति। अत्र धर्मशब्दस्य प्रयोगः मीमांसकैः नैयायिकैश्च पार्थक्येन क्रियते। नैयायिकैः धर्मशब्दप्रयोगः क्रियते यागादिकर्मभ्यः जायमान पुण्ये,
एवमेव निषिद्धकर्मभ्यः जायमान पापे अधर्मशब्दप्रयोगः क्रियते न्यायदर्शने वैशेषिकदर्शने। मीमांसादर्शने तु पुण्यस्य पापस्य वा हेतुभूतं यत् कर्म तदुच्यते धर्माधर्मपदे इति भेदः। परन्तु अधुना अत्र सूत्रे श्रौतधर्मनिरूपणमित्यस्ति। श्रुत्युक्तधर्माणां निरूपणमित्युक्तौ श्रुत्युक्तकर्मणां निरूपणं, पुण्यजनकानां कर्मणां निरूपणम् अत्र कृतमस्ति। पूर्वं तु निरूपितं यत् कर्म तत् पुण्यजनकं न, श्रुत्युक्तं न, लौकिकं कर्म। अधुना उच्यमानं निरूप्यमाणं यत् कर्म तद्भवति श्रौतं, श्रुत्युक्तं, वेदोक्तं, पुण्यजनकम्, अदृष्टजनकम्। तत्रापि प्रथमे आह्निके दानप्रतिग्रहधर्मविवेकः। दानं नाम किं, प्रतिग्रहो नाम कः इत्यादीनां निरूपणम् अत्र अस्ति। स्वस्वत्वध्वंसविशिष्ट परस्वत्व अनुकूल इच्छा दानम्। यथा गवी अत्र मम स्वत्वं मास्तु तस्य ब्राह्मणस्य स्वत्वमत्र भवतु इति इच्छा यदा जायते तदानीं गोः दानं कृतम् इति व्यवहारः। विपरीतमेव भवति प्रतिग्रहस्य निरूपणम्। यः गाम् इच्छति कस्यचित् धनिकस्य सकाशात्, तदानीं तस्य इच्छा भवति एषा गौः मम भवतु इति। दानस्थले स्वस्वत्वध्वंसविशिष्ट परस्वत्व अनुकूला इच्छा। यः ददाति राजा धनिकः, तस्य इच्छा भवति मम स्वत्वम् इतः निवर्तताम्, तस्य स्वत्वम् आगच्छतु इति। यः प्रतिगृह्णाति तस्य विपरीततया इच्छा, मम स्वत्वमत्र भवतु, तदीयस्वत्वं तत्र मास्तु। अग्रिम आह्निके भवति चातुराश्रम्य उचितधर्मनिरूपणम्। चातुराश्रम्येति चत्वारः आश्रमाः चातुराश्रम्यम्। अत्र शी प्रत्ययः अस्ति स्वार्थे एव, अतिरिक्तः अर्थः अत्र न बोध्यते। चत्वारः आश्रमाः एव चातुराश्रमः। चतुर्णाम् आश्रमाणाम् उचिताः ये धर्माः त एव भवन्ति चातुराश्रम्य उचितधर्माः। ब्रह्मचर्यं, गार्हस्थ्यं, वानप्रस्थः, सन्न्यासः इति चत्वारः ये आश्रमाः भवन्ति, तत्तदाश्रमाणाम् उचिताः ये धर्माः कर्माणि तेषां निरूपणम् अत्र अस्ति। कर्मणाम् उत्पत्तिविनाशप्रक्रिया अत्र उच्यते। आदौ क्रिया, ततो विभागः, ततः पूर्वसंयोगनाशः, ततः उत्तरदेशसंयोगः, ततः क्रियानाशः इति। इत्थं क्षणचतुष्टयं तिष्ठति क्रिया इति, लौकिकी क्रिया। वेदेषु उक्तानि यानि कर्माणि तानि तु कर्माणि एतादृशानां लौकिककर्मणां बहूनां समुदायः। यथा यागः इति स्वीक्रियताम्, अथवा अग्रे आगमिष्यति, पूर्वमपि आगतं दानं प्रतिग्रहः इत्येवं। तत्र स्थले बहूनां कर्मणां, क्षणचतुष्टय अवस्थायि कर्मणां बहूनां समावेशः भवति। दीर्घकालं यावत् तिष्ठति अत्र कर्म, यथा यागः भवति, पुनः गङ्गास्नानादिकं भवति, पुनः अग्रे कथयिष्यति सूत्रकारः। अभिषेचन, उपवास, ब्रह्मचर्य, गुरुकुलवास, वानप्रस्थ, यज्ञ, दान, प्रोक्षण, दिङ् नक्षत्रकालनियमाश्च अदृष्टाय इति सूत्रम्। अभिषेचनं तीर्थस्नानं, गङ्गादिस्नानम्। उपवासः, उपवासः प्रायः दिनव्यापी भवति। पुनः ब्रह्मचर्यम् अनेकवर्षव्यापी, गुरुकुलवासः अपि तथैव। वानप्रस्थ, यज्ञः, दानं, प्रोक्षणं, दिङ्नियमः, नक्षत्रनियमः, कालनियमः।
इति इमानि सर्वाण्यपि कर्माणि इत्येव परिगण्यन्ते। वेदोक्तकर्माणि वेदोक्तधर्माः एतेषां सर्वेषामपि प्रयोजनमस्ति अदृष्टम्। अग्रे सप्तमाध्याये गुणसमवायप्रतिपादनम्। तत्रापि प्रथमे बुद्धिनिरपेक्षगुणप्रतिपादनं, द्वितीये तत्सापेक्षगुणप्रतिपादनं समवायप्रतिपादनञ्च। गुणानां प्रतिपादनं क्रियते, समवायस्यापि प्रतिपादनं क्रियते अस्मिन् अध्याये। तत्र प्रथमान्निके सप्तमाध्यायस्य प्रथमान्निके कतिपयगुणाः निरूपिताः, के बुद्धिनिरपेक्षगुणाः निरूपिताः। बुद्धिनिरपेक्षगुणाः बुद्धिसापेक्षगुणाः इति गुणानां द्वैविध्यं भवति। गुणाः आहत्य 40 भवन्ति। यद्यपि सूत्रकारेण 40 नोक्ताः, तथापि केचन गुणाः अत्र प्रशस्तपादभाष्ये 7 उक्ताः। अवशिष्टाः गुणाः सूत्रकारेण उक्ताः। आहत्य 40 तेषु 40 गुणेषु बुद्धिनिरपेक्षगुणाः भवन्ति बहवः। रूपं रसः गन्धः स्पर्शः एते सर्वे बुद्धिनिरपेक्षगुणाः इत्युच्यन्ते। यतोहि घटे रूपस्य उत्पत्त्यर्थम् अस्मदीया कापि बुद्धिः नापेक्षते। अस्मदीयः कश्चन विशेषगुणः आत्मविशेषगुणः नापेक्षते। अतः रूपरसगन्धस्पर्शादयः बुद्धिनिरपेक्षगुणाः इत्युच्यन्ते। बुद्धिसापेक्षगुणाः केचन भवन्ति, यथा द्वित्वं, परत्वम्, अपरत्वं, द्विपृथक्त्वम् इति। यथा अयङ्घटः अयङ्घटः इत्याकारक अपेक्षा बुद्धिः अस्ति चेदेव ततः परं घटयोः जायते द्वित्वं, द्वित्वसंख्या इत्यतः द्वित्वमिति बुद्धिसापेक्षगुणः। एवं परत्वम् अपरत्वं, दूरत्वं समीपत्वं, ज्येष्ठत्वं कनिष्ठत्वम् एते सर्वेपि बुद्धिसापेक्षगुणाः सन्ति। एतेषां निरूपणम् अग्रिम अन्निके कृतमस्ति। समवायस्य सम्बन्धस्य निरूपणमपि तत्र वर्तते। अष्टमे अध्याये निर्विकल्पक सविकल्पक प्रत्यक्ष प्रमाण चिंतनम्। निर्विकल्पकज्ञानस्य सविकल्पकज्ञानस्य प्रत्यक्षप्रमाणस्य च चिन्तनम्। प्रत्यक्षं द्विविधमिति विभागः अस्ति। निर्विकल्पकज्ञानं सविकल्पकं ज्ञानं, निर्विकल्पकप्रत्यक्षं सविकल्पकप्रत्यक्षमिति। निर्विकल्पकात् परं सविकल्पकप्रत्यक्षं, निर्विकल्पकात् पूर्वम् अपेक्षते सन्निकर्षः। चक्षुरादि इन्द्रियस्य विषयेण घटादिना सन्निकर्षे सति आदौ जायते निर्विकल्पकं प्रत्यक्षं, केवलं विशेषण अवगाहि प्रत्यक्षं। यथा पुरतः अस्ति गौः, चक्षुरिन्द्रियस्य गवा साकं सन्निकर्षे जाते जायते आदौ प्रत्यक्षं गोगत गोत्वरूप विशेषण मात्र अवगाहि प्रत्यक्षं। तच्च प्रत्यक्षम् अप्रत्यक्षं, गोत्वमात्र विषयकं यत् प्रत्यक्षं तत् जातमिति न ज्ञायते। ततः परं जायते एकं प्रत्यक्षम् इयं गौः इत्याकारकं, तत् प्रत्यक्षम् उत्पन्नमिति विज्ञायते। अतः निर्विकल्पकम् अतीन्द्रियं, सविकल्पकं प्रत्यक्षम् ऐन्द्रियकम्। अतएव तस्य उल्लेखोऽपि क्रियते। इयं गौः इति ज्ञानं मम जातम्, अयम् अश्वः इति ज्ञानं मे जातम् इति। तञ्च कः क्रमः? आदौ इन्द्रियस्य सन्निकर्षः विषयेण साकं, ततः निर्विकल्पकं, ततः सविकल्पकम् इति। अत्र प्रत्यक्षप्रमाणं सन्निकर्षः भवति, निर्विकल्पकमपि भवितुमर्हति। प्रमाकरणं प्रमाणं, करणमित्यस्य व्यापारवत्वे सति असाधारणं कारणम् इत्यर्थः। एवमेव फलायोगव्यवच्छिन्नं कारणं करणम् इत्यपि अस्ति। अग्रिमक्षणे एव फलं जनयति यत् कारणं तत् करणमित्युच्यते।
इन्द्रियं भवेदेव प्रत्यक्षजनने, परन्तु इन्द्रियमस्ति चेत् नालं तत् इन्द्रियं यदा विषयेण साकं सम्बध्यते सन्निकृष्यते ततः परमेव प्रत्यक्षम्। इन्द्रियस्य विषयेण साकं सन्निकर्षे सति पुनः विलम्बो नास्ति, अग्रिमक्षणे एव जायते प्रत्यक्षम् इत्यतः सन्निकर्षः भवति करणं। फलायोगव्यवच्छिन्नं कारणं करणमिति। व्यापारवत्वे सति कारणं करणम् इत्यपि अस्ति काचित् परिभाषा। मध्ये कमपि व्यापारम् अपेक्षते चेत् फलस्य जनने तदानीं सः करणम् इति। तदनुसारम् अत्र इन्द्रियं भवति करणं। यतोहि चक्षुरिन्द्रियं प्रत्यक्षफलस्य जननार्थं मध्ये अपेक्षते कञ्चित् व्यापारं। कः व्यापारः? सन्निकर्षः। अग्रिमः अस्ति नवमाध्यायः। तत्र बुद्धिविशेषप्रतिपादनम्। बुद्धिविशेषाणां ज्ञानविशेषाणां प्रतिपादनमस्ति अस्मिन् अध्याये। बुद्धिविशेषः ज्ञानविशेषः इत्यनेन अधुना अनुमितिः स्वीक्रियते। यतोहि अस्मिन् वैशेषिकदर्शने प्रमाणद्वयमेव अङ्गीकृतं, प्रत्यक्षप्रमाणम् अनुमानप्रमाणं। तर्हि प्रत्यक्षप्रमाणस्य फलं प्रत्यक्षज्ञानं निरूपितमेव, अनुमानप्रमाणस्य फलम् अनुमितिः। उपमितिः शाब्दबोधो वा अतिरिक्तज्ञानमस्ति इति एतिः नाङ्गीकृतं। तस्मात् अवशिष्टबुद्धिविशेषः कः? अनुमितिः। तत्र अनुमानस्यापि निरूपणं कृतमस्ति। अस्य इदं कार्यं कारणं संयोगी विरोधि समवायि चेति लैङ्गिकं नाम लिङ्गवशात् जायमानं लिङ्गज्ञानादीनम् अनुमितिः इत्यर्थः। लिङ्गं त्रिविधम् इति विभागः कृतः न्यायदर्शने। तदनुसारं तत्र अनुमानं त्रिविधम् इति प्रतिपादितम्। अत्र अनुमानस्य इतोपि अधिकप्रकाराः प्रदर्शिताः। कार्यं कारणं संयोगी विरोधि समवायि चेति पञ्चविधं लिङ्गं प्रदर्शितम्। इतोपि अवान्तरभेदाः सन्ति। यद्यपि नातिरिच्यन्ते प्रत्यक्षात्, तथापि विशिष्टवेषेण व्यपदेशस्तु वर्तते लोके इत्यतः तेषामपि निरूपणं कृतं। यथा स्वप्नः तथा स्वप्नः। स्मृतेः निरूपणमस्ति। आत्ममनसोः संयोगविशेषात् संस्काराच्च स्मृतिः। स्मरणस्य निरूपणं। स्वप्नस्य निरूपणं स्वप्नान्तिकम् इत्यपि किञ्चित्। तत्र कारणमपि निरूपयति सूत्रकारः। धर्माच्च इन्द्रियदोषात् संस्कारदोषाच्च अविद्या। एतावता प्रमात्मकं ज्ञानं विद्यात्मकं ज्ञानं प्रतिपादितम्। इतः परम् अविद्या भ्रमः प्रतिपाद्यते। तत्र किं कारणं? भ्रमस्य जनने इन्द्रियदोषात् संस्कारदोषाच्च अविद्या इति। तत् दुष्टज्ञानम्। अदुष्टं विद्या। दोषवशात् जायमानं यत् ज्ञानं तत् उच्यते अविद्या इति। दोषं विना जायते यत् ज्ञानं तदुच्यते विद्या इति। अदुष्टं विद्या। अदुष्टं ज्ञानं विद्या, दुष्टं ज्ञानम् अविद्या। अन्ते एकं सूत्रमस्ति। आर्षं सिद्धदर्शनञ्च धर्मेभ्यः। आर्षदर्शनं सिद्धदर्शनम् इति ज्ञानद्वयमत्र प्रतिपादितं सूत्रकारेण। तत्र कारणं भवति धर्मः। आम्नाय विधातॄणां यत् ज्ञानं तत् आर्षमित्युच्यते। आम्नाय विधातॄणाम् इत्यादि पङ्क्तिरस्ति प्रशस्तपादभाष्ये। आम्नायः वेदः, वेदस्य विधातारः इत्युक्तौ वेदस्य स्रष्टारः इति न, वेदस्य द्रष्टारः। वेदवाक्यानि दृष्टानि अतैव ऋषिर्दर्शने इति। तेषां ऋषीणां यत् ज्ञानम् उत्पन्नं
तत् उच्यते आर्षमिति। अलौकिकार्थविषयकं ज्ञानं तत् कथम् उत्पन्नं, तत्र किं कारणं, धर्मः। एवमेव सिद्धदर्शनं लोकेऽपि तत्र प्रतिभावशात् जायते ज्ञानं, प्रातिभम् इत्यपि एकः प्रकारः दर्शितः अस्ति व्याख्याने प्रशस्तपादभाष्ये। अत्रापि कारणं धर्मः। इदञ्च ज्ञानं कदाचित् लौकिकानामपि भवितुमर्हति इत्यत्र एकम् उदाहरणं दर्शितं प्रशस्तपादाचार्यैः। यथा कन्यका ब्रवीति, श्वो मे भर्ता आगमिष्यति अथवा श्वो मे भ्राता आगमिष्यति इति हृदयं मे कथयति इति लोकेऽपि अनुभूयते। साधारणजनाः तथापि ते पूर्वमेव अनुभवन्ति किमपि इष्टम् अथवा अनिष्टं यत् भविष्यति, तत्सर्वमपि अत्रैव अन्तर्भवति। परन्तु एतेषां ज्ञानानाम् अतिरिक्तत्वं तु नास्ति। अनयोर्मध्येव क्वचित् अन्तर्भावः क्रियते। अनयोर्मध्ये नाम अनुमितो अन्तर्भावः न सम्भवति, लिङ्गविशेषात् जायमानं न, अतः प्रत्यक्ष एव अन्तर्भावः। प्रत्यक्षस्यापि पुनः अवान्तरभेदः करणीयः भवति। अन्ते दशमे अध्याये अनुमानभेदप्रतिपादनम्। संक्षेपेण यद्यपि उक्तमासीत् पूर्वं, तथापि विस्तरेण अत्र प्रदर्श्यते अनुमानम्। दशमाध्याये भरतभुवि परिलसित काव्य मनोज्ञ भाषा संस्कृतम्।